नवग्रह पीड़ा से मुक्ति पाने के लिए नवग्रह पीड़ा स्तोत्र को 11 बार श्रवण करें। बहुत ही प्रभावशाली स्तोत्र है। पाठ शुरू करेंगे। नवग्रह पीड़ा हर स्तोत्रम सिंदूरारुण रक्तांगः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्तास्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवो भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदाकाल मीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहकेतु रैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्ण लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गकेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदाकालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्तास्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवो भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदाकाल मीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो
ग्रहपीडां व्यपोहतु। भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु। नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु। धूम्राकारो ग्रहकेतु रैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्ण लोचनैश्च विभीषणः। पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम। खड्गकेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजन्म ग्रहपीडां व्यपोहतु। एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः। गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु। जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु। पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवो भक्तो रुद्रार्चनपरायणः। रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा। कुङ्कुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु। धातुचामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदाकाल मीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः। ग्रहपीडां विनिर्जित्य करोतु विजयं सदा। हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु। भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु। नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु। धूम्राकारो ग्रहकेतु रैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्ण लोचनैश्च विभीषणः। पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम। खड्गकेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजन्म ग्रहपीडां व्यपोहतु। एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः। गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु। जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु। पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवो भक्तो
रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदाकाल मीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहकेतु रैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्ण लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गकेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदाकालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवो भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदाकाल मीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहकेतु रैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्ण लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गकेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु
एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवो भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदाकाल मीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहकेतु रैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्ण लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गकेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजन्मा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवो भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदाकाल मीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु
भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहकेतु रैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्ण लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गकेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवो भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातुचामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदाकाल मीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहकेतु रैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्ण लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गकेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवो भक्तो रुद्रार्चनपरायणः
रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा। कुङ्कुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु। धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदाकाल मीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा। हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु। भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु। नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु। धूम्राकारो ग्रहकेतु रैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्ण लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम। खड्गकेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजन्म ग्रहपीडां व्यपोहतु। एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु। जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु। पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवो भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा। कुङ्कुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु। धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदाकाल मीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा। हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु। भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु। नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु। धूम्राकारो ग्रहकेतु रैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्ण लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम। खड्गकेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजन्म ग्रहपीडां व्यपोहतु। एते ग्रहा महात्मानो
महेशार्चन भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः। करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः। सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः। अङ्गारकः शिवो भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः। ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युत्करतः सदा। शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातुचामीकरच्छायः सर्वज्ञानकृतालयः। बृहस्पतिः सदा काल मीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः। ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः। शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः। शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहकेतु रैशान्यां दिशि संस्थितः। वर्तुलोतीव विस्तीर्ण लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः। घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गकेटकहस्तश्च वरेण्यो वरदः शुभः। शिवभक्तश्चाग्रजन्म ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। नवग्रहपीडाहरस्तोत्रं संपूर्णम्। नवग्रह पीड़ा दूर करने के निमित्त आप इस नवग्रह स्तोत्र को श्रवण करें, पाठ करें, आपको फल अवश्य प्राप्त होगा। और यदि आप चैनल में नए हैं तो चैनल को सब्सक्राइब कर लें, वीडियो शेयर करें, लाइक करें एवं आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को अवश्य दबाएं। मिलते हैं आगामी वीडियो में। हर हर महादेव।